सुप्रभातं सर्वेषां कक्षायाः आरम्भं कुर्मः। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। अद्य वयम् अष्टादशपाठस्य अनुवादाभ्यासः इति पाठस्य अभ्यासं कुर्मः। तत्र आदौ भवन्तः एव प्रयत्नं कुर्वन्तु अनुवादं कर्तुम्, अनन्तरम् अहं दर्शयामि। तथा च षष्टिसंवत्सराः इत्यस्य पुनरावर्तनं कुर्मः। सर्वेपि संवत्सरान् स्मरन्ति इति चिन्तयामि। प्रकाश मोहिनी भगिनी। नमो नमः। नमो नमः। षष्टि संवत्सरः प्रभवो विभवा शुक्लः प्रमोदूतः प्रजापतिः आंगिरा श्रीमुखो भावो युवो धाता तथेश्वरः बहुधान्यः प्रमाति च विक्रमो वृषवत्सरः चित्रभानु स्वभानुश्च तारणा पार्थिवो व्ययः। धन्यवादः भगिनी। धन्यवादः। अग्रे रजनी भार्गव महोदय। राम राम राम। राम राम राम। प्रभुवो विभवः शुक्लः प्रमोदूतः प्रजापतिः आंगिरः श्रीमुखो भावो युवो धाता तथेश्वरः बहुधान्यः प्रमाथि च विक्रमो वृषवत्सरः चित्रभानु स्वभानुश्च तारणः पार्थिवो व्ययः। धन्यवादः भगिनी। धन्यवादः। अग्रे संध्या भगिनी। हरि ओम भगिनी। हरि ओम। सर्वजितु सर्वधारी च विरोधी विकृतिकरः नन्दनो विजयश्चैव जयो मन्मत दुर्मुखौ हेमलम्बो विलम्बश्च विकारी शार्वरी प्लवः शुभकृत् शोभकृत् क्रोधी विश्वावसु प्रजाभवौ पराभवौ विश्वावसु पराभवौ। सम्यक् भगिनि। सत्यजित् महोदय। नमो नमः। नमो नमः। सर्वजित् सर्व धारी च विरोधी विकृतिः स्वरः नन्दनो स्वरः नन्दनो विजयश्चैव जयो मन्मत दुर्मुखो हेमलम्बो विलम्बश्च विकारी सर्वरिप्लवः शुभकृत् शोभकृत् क्रोधी विश्वावसु पराभवो। सम्यक् महोदय। धन्यवादः।
लीना भगिनी। राम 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 भगिनी। राम राम राम। प्लवंग कीलक सौम्य प्लवंग कीलक सौम्य साधारण विरोधीकृत परिधावी प्रमादी च आनंदो राक्षसो नलः पिंगल कालयुक्तिश्च सिद्धार्थो रौद्र दुर्मती दुंदुभीरुधिरोद्गारी रक्ताक्षी क्रोधनोक्षयः। धन्यवाद भगिनी। जयश्री भगिनी। नमस्ते। प्लवंग कीलक सौम्य साधारण विरोधी कृत परिधावी प्रमादी च आनंदो राक्षसो नलः पिंगलः कालयुक्तिश्च सिद्धार्थो रौद्र दुर्मति दुंदुभीरुधिरोद्गारी रक्ताक्षी क्रोधनोक्षयः। धन्यवादः। धन्यवादः। वयम् इदानीं इत्युक्ते पठनाभ्यासः अस्माकं जातः अस्ति, अतः अस्माकं पठनशैली अपि परिवर्तनीयं भवति। उदाहरणार्थं यत्र जिह्वामूलीयः अथवा उपध्मानीयः करणीयः अथवा महाप्राण उच्चारणं दीर्घस्य उच्चारणम् इत्यादिकं सम्यक् करणीयं भवति। उदाहरणम् अत्र दर्शयामि। प्लवङ्गः कीलकः सौम्यः, अत्र अग्रे ककारः अस्ति, प्लवङ्गः इत्यत्र अग्रे ककारः अस्ति कीलकः इत्यत्र, अतः प्लवङ्गः कीलकः सौम्यः, कीलकः अनन्तरं सौम्यः सकारः अस्ति, अतः सकारं द्विधा उच्चारणं कुर्मः। कीलकः सौम्यः आग्रहः दातव्यः, प्लवङ्गः कीलकः सौम्यः साधारणविरोधिकृत परिधावी प्रमादी च आनन्दो राक्षसो नलः। अत्र यदि पद पङ्क्तेः छेदं कर्तुं न इच्छन्ति तदानीं प्लवङ्गः कीलकः सौम्यः साधारणविरोधिकृत परिधावी प्रमादी च आनन्दो राक्षसो नलः इति एवं पठनीयं भवति। अपरत्र प्रथमश्लोके प्रभवो विभवः शुक्लः, अत्र यत्र पकारः अग्रे भवति अत्र प्रमोदूतः प्रजापतिः, प्रमोदूतः प्रजापतिः इति सामान्यस्तरे कथयामः। यदा अभ्यासं वयं कुर्मः तदानीं प्रमोदूतः प्रजापतिः प्रभवो विभवः शुक्लः प्रमोदूतः प्रजापतिः आङ्गिरश्रीमुखो भावो युवो धाता तथेश्वरः बहुधान्यः प्रमाथी च विक्रमो वृषवत्सरः चित्रभानुस्वभानुश्च तारणः पार्थिवो व्ययः इति एवम् उच्चारणं करणीयं भवति। एतत् पूर्वमपि उक्तम् इति चिन्तयामि। अग्रे